પાત્ર એવું કહે જળ પધરા માટે આગળ એક પાત્ર રાખો પ્રિયતા એમ બોલીએ અને થોડું થોડું જણે માં પધરા જવાનું બેનો હાથ લગાવી રાખે તેથી કર્ણ પૂર્ણ ગ્રહ જ્ઞાની દેવતા તેથી કર્ણે સમુનિ ધાન દેવતે પ્રિયતા દુર્ગા મંડલ્યો પ્રિયતા દુર્ગા દુર્ગા પ્રિયતા દુર્ગા દુર્ગા પ્રિયતા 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 બ્રહ્મણ બ્રહ્મણ્ય પ્રિયતા રોગ્ય પ્રિયતા ધાવેલે પ્રિયતા फल कण्ठपट्टतो प्रातःसूर्योत्पन्नतो पुण्यः कालान् वादयिते वाच्यतान् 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 हाथ जोड़ी રાખવાને યજમાનો બ્રાહ્મ્યં પુણ્યં મહદ્યત્તા સુટ્ટોત્પાદનકારકા વૃક્ષોદ્ભવં નિત્યં તત્પુણ્યાહં ભ્રવન્તુનઃ જા યજમાનો મારી સાથે બોલો ભો દેવાઃ ભો બ્રાહ્મણઃ મહિયા સા કુટુંબે મહાજના नमस्कुर्वाणाय आशीर्वचन अवेक्षमाणाय मया नवकुंडात्मक दुर्गा होम कर्मणः पुण्याः कल्याण वृद्धे भक्ति श्रीः अस्तुते भवन्तु अस्तु कल्याणमस्तु नागा नदियो कृष्णपदानि च धोनि पदा विजगणे विष्णु पुण्यं पुण्यं दीर्घमायुस्तुति भवन्तो विष्णुपदानि च नमस्ते रुद्रमन्यव उतो तैखवे नमः दुर्गानागानुश्रोदानि च त्रीणि पदा नागानद्यो कृष्णपदानि च त्रीणि पदा विजगणे विष्णुनारायणं पुण्यं पुण्यं दीर्घमायुस्तुति भवन्तो विष्णुपदानि च नमस्ते रुद्रमन्यव उतो तैखवे नमः दुर्गानागानुश्रोदानि च त्रीणि पदा पुनोत्रावन्तु सर्वचितमस्ति भवन्तु ओम दीर्घमायु शय शांति पुष्टि तुष्टि श्री यशो विजया विजय वित्तम बहुपुत्र बहुतरं चायुष्यं चारंतम दीर्घमायु धैर्य धन्ये भक्ते भक्ते धैर्याद्रे वित्तम बहुतरं चायुष्यं यं कृत्वा सर्वदेव यज्ञ क्रिया कर्मारंभां भातृश्च वाच्यता देवी हरियामदे बावरं पशुमां समजता धैर्यं यं समागोषस्तनो देशे नहि देवहितं जरायु रमजमनियमतमत्वाभ्याद्रुमयादुदादुदानं भवेदं ब्रह्मणानं परसमाधिनं समाहितं मनसस्पः शिवसदभूममहत्तासमः यजमान ग्रहे शान्तिरन्तो सच्चिये नमः ओम मेधाय नमः ओम सावित्र्ये नमः ओम विजयाय नमः ओम जयाय नमः ओम देवसेनाय नमः ओम शोधाय नमः ओम स्वाहाय नमः ओम भद्रुभ्यो नमः ओम भगवद्रुभ्यो नमः ओम भक्त्यै नमः ओम पुष्ट्यै नमः ओम पुष्ट्यै नमः सवारा कुलदेवी चामुंडा माता जब आपले वरा चामुंडा देवी नमः यामी स्थापयामी ब्राह्मण दैत्य जय गवर्णिकार देवताओं पूजा करिए साथे साथे अपने अपना पितरों ने पण याद करवा જોઈએ એટલે હાથ જોડી તમારા ગુજરી કે અવિરુદ્ધ ડાંબેવાનો પિતાજી દાદા પરદાદા બા દાદી પરદાદી મોહારમાં નાના પરનાના વિપરનાની નાની પરનાની અને વિપરનાની હાથ જોડી આંખો બંધ કરી સ્મરણ કરવાનું નામ આવડે તો લેવાનું નકર બ્રહ્મા વિષ્ણુ મહેશ ગંગા યમુના સરસ્વતી અંબેજરાય स्वदाभ्यः सदा नमः
पितामहेभ्यः सदाभ्यः सदा नमः नरलोके भजन्तपितरो भजनपितरः पितरः सन्ततम् पूर्णचन्द्र बिम्बानकारी कनको चमकान्ति कान्ता अति अद्भुतं प्रथमं पुरुषार्थधातु भक्तं विरोध सहसा महिषासुरेण भक्तुकर दृष्ट्वा तु देव कुपितं भृगुविकराला मुदितश्च साङ्ग सत्यव्यन्न सत्य प्राणानुभोज महिषिष्टदेव चित्रं किरीजीव्यते हि कृपितान् આપણે વધારી નાખો ને ટોકરું ખાઈ જાય બધા વધારી નાખો થોડે પાછું ન કરાય હરિ ઓમ યા દેવી સર્વભૂતેષુ શક્તિરૂપેણ સંસ્થિતા વધારી નાખજો નમસ્તસ્યે નમો નમઃ યા દેવી સર્વભૂતેષુ માતૃરૂપેણ સંસ્થિતા नमस्तस्ये नमः तस्ये नमो नमः हेलो हेलो विचार करे છે હા હા યાર આ વિચારે છે हेलो જોતા હતા યા હાલા नितवाद भूतानि सर्वेषु दिव्यसुरदिव्यगणादिकेषु क्षमा भूरे चाहवेषु चरितानि तवाद भूतानि सर्वेषु दिव्यसुरदिव्यगणादिकेषु भगवता त्रिगुणाभिभूषौ लघुनावशैव हरिहर विभिरभ्यपारा वाद्वयाखिलमिदं जगदौषभूता भव्यागृधैः परमा प्रभुरेश्वराध्याये सत्सः नवे नवकुण्ड हरिकनकोत्तम कांति कांतमद्भुतं बृहत मातरु सा तथाधीव ब्रिंगिन जमड़े विचे में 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 ब्रिंगिन जमड़े विचे ब्रिंगिन जमड़े विचे में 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 ब्रिंगिन जमड़े विचे में
स्वाहा ओम ऐं ह्रीं क्लीं चमड़े विच्चे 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 स्वाहा ओम ऐं ह्रीं क्लीं चमड़े स्वाहा ओम ऐं ह्रीं क्लीं चमड़े विच्चे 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 स्वाहा ओम ऐं ह्रीं क्लीं चमड़े स्वाहा देवी त्वं भक्तसुलभे सर्वकार्यविदायिनी कलो हि कार्यसिद्ध्यर्थमुपायं ब्रूयत्नतः देवी उवाच शृणु देव प्रवक्ष्यामि कलो सर्वेष्टसाधनं मया तवेव स्नेहेन बिम्बास्तुति प्रकाश्यते ॐ ज्ञानेन विदेतांसि देवी भगवती सा पदादा कुष्यमोहाय महामाया प्रयच्छते दुर्गे स्मृतार्षवेदिमसे सदन्तः स्वस्ते स्मृतामतिमतीव शुभां ददासे दारिद्र्यदुःखविहारिणि कातुलन्या सर्वोपकारकरणाय सदा प्रचित्ता बालां शिवपुरं महिषासुरसिया सम्महता जनपदे सुरनायिधेशा सम्यसांसि न च गतिधर्मवर्गा व्यासदेव निभृतं भगवत्यदारा एषा शवाभ्युदयदा भवते प्रसन्ना हर्याणि देवि सकलानि सदेव प्रतिदिनं निवृते करोति स्वर्गप्रयाति ततो भवतो प्रसादा लोकत्रयोऽपि फलदा ननु देवि तेन स्वस्ति स्मृता परिमते वसुभां ददाते रुद्रदुःखभयहारिणि कात्वदान्या सर्वोपसदानचित्ता देहते जगदुपैति सुखं दधेति कुर्वन्तु नाम नरकार्यचिराय पापाय ब्राह्मणात्मदिदं मदिवं भुवन्तु अतोऽपि नमः पुण्यं सुदेवे भवति